प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रिश्च महागौरीति चाष्टमम् नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तितः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना यः पठे शृणुयादपि स सप्तजन्मकृतं पापं विनश्यति। स सर्वदा धनधान्य ऐश्वर्य आरोग्यादिसुखसम्पदा लभति। इति श्रीनवदुर्गास्तोत्रं सम्पूर्णम्।